नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो उवाजायाणं नमो लोये सवसावणं एसो पञ्चनमकारो सवपावपणासनो मङ्गलानं च सव्वेसिं परमं होयि मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो उवाचायाणं नमो लोये सवसावणं एसो पञ्च नमो कारो सवपावपणासनो मङ्गलानं च सवेसिं मङ्गलानं च सवेसिं परमं होयि मङ्गलं नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो उवाचायाणं नमो लोये सवसावणं एसो पञ्च नमो कारो सवपावपणासनो मङ्गलानं च सवेसिं मङ्गलानं च सवेसिं परमं होयि मङ्गलं नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो उवाचायाणं नमो लोये सवसावणं एसो पञ्चनमकारो एसो पञ्चनमकारो सव पावपणासनो मङ्गलानं च सवेसिं परमं होयि मङ्गलं परमं होयि मङ्गलं परमं होयि मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो उवाचायाणं नमो लोये सवसावणं एसो पञ्च नमो कारो सवपावपणासनो मङ्गलानं च सवेसिं मङ्गलानं च सवेसिं परमं होयि मङ्गलं नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो उवाचायाणं नमो लोये सवसावणं एसो पञ्च नमो कारो सवपावपणासनो मङ्गलानं च सवेसिं मङ्गलानं च सवेसिं परमं होयि मङ्गलं नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो उवाचायाणं नमो लोये सवसावणं एसो पञ्च नमो कारो सवपावपणासनो मङ्गलानं च सवेसिं मङ्गलानं च सवेसिं परमं होयि मङ्गलं नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो उवाचायाणं नमो लोये सवसावणं एसो पञ्च नमो कारो सवपावपणासनो मङ्गलानं च सवेसिं मङ्गलानं च सवेसिं परमं होयि मङ्गलं नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो उवाचायाणं एसो पञ्च नमो कारो सवपाव पणासनो
मङ्गलानं च सवेसिं मङ्गलानं च सवेसिं परमं होयि मङ्गलं परमं होयि मङ्गलम् नमो अरिहन्ताणं नमो अरिहन्ताणं नमो सीताणं नमो आयोनियाणं नमो उमचायाणं नमलो सवसौणं एसो पञ्चनमुकारो सवपावपणसणो मङ्गलानं च सवेसिं परमं होयि मङ्गलं परमं होयि मङ्गलं नमो अरिहन्ताणं नमो सीताणं नमो आयोनियाणं नमो उमचायाणं नमलो सवसौणं एसो पञ्चनमुकारो सवपावपणसणो मङ्गलानं च सवेसिं परमं होयि मङ्गलं परमं होयि मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयोनियाणं नमो उमचायाणं नमलो सवसौणं एसो पञ्चनमुकारो सवपावपणसणो मङ्गलानं च सवेसिं परमं होयि मङ्गलं नमो अरिहन्ताणं नमो अरिहन्ताणं नमो सीताणं नमो आयोनियाणं नमो उमचायाणं नमलो सवसौणं एसो पञ्चनमुकारो सवपावपणसणो मङ्गलानं च सवेसिं परमं होयि मङ्गलं नमो अरिहन्ताणं नमो सीताणं नमो आयोनियाणं नमो उमचायाणं नमलो सवसौणं एसो पञ्चनमुकारो सवपावपणसणो मङ्गलानं च सवेसिं परमं होयि मङ्गलं परमं होयि मङ्गलं नमो अरिहन्ताणं नमो अरिहन्ताणं नमो सीताणं नमो आयोनियाणं नमो उमचायाणं नमलो सवसौणं एसो पञ्चनमुकारो सवपावपणसणो मङ्गलानं च सवेसिं
नमलो एसव साहुणाम् एसो पंच नमोकारो सब पावा पणासळो मंगलारं च समेसिं परमं होई मंगलम् परमं होई मंगलम् नमो अरिहन्ताणां नमो सीताणां नमो आयार्याणां नमो वज्रायाणां नमलो एसव साहुणाम् एसो पंच नमोकारो सब पावा पणासळो मंगलारं च समेसिं परमं होई मंगलम् परमं होई मंगलम् नमो अरिहन्ताणां नमो नमो सीताणां नमो आयार्याणां नमो वज्रायाणां नमलो एसव साहुणाम् एसो पंच नमोकारो सब पावा पणासळो मंगलारं च समेसिं परमं होई मंगलम् परमं होई मंगलम् नमो अरिहन्ताणं नमो सीताणां नमो आयर्याणं नमो वज्रायाणं नमलो एसव साहुणाम् एसो पंच नमोकारो सब पाव पणासळो मंगलारं च समेसिं परमं होई मंगलम् नमो अरिहन्ताणं नमो नमो सीताणां नमो आयर्याणां नमो नमो वज्रायाणां नमलो एसव साहुणाम् एसो पंच नमोकारो सब पाव पणासळो मंगलारं च समेसिं परमं होई मंगलम् नमो अरिहन्ताणां नमो सीताणां नमो आयर्याणां नमो वज्रायाणां नमलो एसव साहुणाम् एसो पंच नमोकारो सब पाव पणासळो मंगलारं च समेसिं परमं होई मंगलम् परमं होई मंगलम् नमो अरिहन्ताणं नमो नमो सीताणां नमो आयर्याणां नमो वज्रायाणां नमलो एसव साहुणाम् एसो पंच नमोकारो सब पाव पणासळो मंगलारं च समेसिं परमं होई मंगलम् नमो अरिहन्ताणां नमो नमो सीताणां नमो आयर्याणां नमो वज्रायाणां नमलो सब साहुणाम् एसो पंच नमोकारो सब पाव पणासळो मंगलारं च
नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोय सावसावणं एसो पंचनमोकारो सवपावपणासनो मंगलानं च सवेसिं परमं होय मंगलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवजायाणं नमो लोये सवसाहुणं एसो पंचनमोकारो सवपावपणासनो मंगलानं च सवेसिं परमं होय मंगलं नमो अरिहन्ताणं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवजायाणं नमो लोये सवसाहुणं एसो पंचनमोकारो सवपावपणासनो मंगलानं च सवेसिं परमं होय मंगलं परमं होय मंगलं परमं होय मंगलं।